नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः 37तमः श्लोकः अहमत्र पठामि। अर्जुन उवाच अयदि श्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कागतिं कृष्ण गच्छति। अतः श्लोकस्य पदच्छेदः अयदिः श्रद्धया उपेतः योगाद् चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। अनन्तरमन्वयः अर्जुनः उवाच कृष्ण श्रद्धया उपेतः अपि अयदिः योगाद् चलितमानसः योगसंसिद्धिम् अप्राप्य कां गतिं गच्छति। अन्ते सारांशश्च। अर्जुनः भगवान् कृष्णं प्रति इत्थम् उवाच भो कृष्ण यः श्रद्धावानपि योगसिद्धिविषये स्वस्य यज्ञे विफले जाते चञ्चलमानसात् योगसिद्धिम् अप्राप्ते सति सः का गतिं प्राप्नोति इति सन्देहः अर्जुनः भगवान् कृष्णं प्रति पृच्छति। धन्यवादः।